श्री पार्वती पंचक श्री गणेशाय नमः। विनोद मोद मोदितादयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि तदन्धकान्त कान्तक प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा अशेष वेश शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम् विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनि। विनोद मोद मोदितादयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि तदन्धकान्त कान्तक प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा अशेष वेश शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम् विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनि। विनोद मोद मोदितादयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि तदन्धकान्त कान्तक प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा अशेष वेश शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम् विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनि। विनोद मोद मोदितादयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा। अखंड गंड दंड मुंड मंडली विमंडिता प्रचंड चंड रश्मि रश्मि राशि शोभिता शिवा। अमंद नंदी नंदिनी धराधरेन्द्र नंदिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी। तदंध कांत कांतका प्रियेश कांत कांतका मुरारी कामचारी काम मारी धारिणी शिवा। अशेष वेश शून्य देश भरत्रिकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता। जितस्वशिञ्चितालि कुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससंभ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा। अधीन दीन हीन वारि हीन मीन जीवना ददातु संप्रदानिशं वशं वदार्थमाशिषम्। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणि। निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदिता दयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा। अखंड गंड दंड मुंड मंडली विमंडिता प्रचंड चंड रश्मि रश्मि राशि शोभिता शिवा। अमंद नंदी नंदिनी धराधरेन्द्र नंदिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी। तदंध कांत कांतका प्रियेश कांत कांतका मुरारी कामचारी काम मारी धारिणी शिवा। अशेष वेश शून्य देश भरत्रिकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता। जितस्वशिञ्चितालि कुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससंभ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा। अधीन दीन हीन वारि हीन मीन जीवना ददातु संप्रदानिशं वशं वदार्थमाशिषम्। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणि। निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदिता दयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा। अखंड गंड दंड मुंड मंडली विमंडिता प्रचंड चंड रश्मि रश्मि राशि शोभिता शिवा। अमंद नंदी नंदिनी धराधरेन्द्र नंदिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी। तदंध कांत कांतका प्रियेश कांत कांतका मुरारी कामचारी काम मारी धारिणी शिवा। अशेष वेश शून्य देश भरत्रिकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता। जितस्वशिञ्चितालि कुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससंभ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा। अधीन दीन हीन वारि हीन मीन जीवना ददातु संप्रदानिशं वशं वदार्थमाशिषम्। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणि। निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदिता दयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा। अखंड गंड दंड मुंड मंडली विमंडिता प्रचंड चंड रश्मि रश्मि राशि शोभिता शिवा अमंद नंदी नंदिनी धराधरेन्द्र नंदिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी तदंध कांत कांतका प्रियेश कांत कांतका मुरारी कामचारी काम मारी धारिणी शिवा अशेष वेश शून्य देश भरत्रिकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीन हीन वारि हीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषं विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्य लास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी विनोद मोद मोदितादयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखंड गंड दंड मुंड मंडली विमंडिता प्रचंड चंड रश्मि रश्मि राशि शोभिता शिवा अमंद नंदी नंदिनी धराधरेन्द्र नंदिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी तदंध कांत कांतका प्रियेश कांत कांतका मुरारी कामचारी काम मारी धारिणी शिवा अशेष वेश शून्य देश भरत्रिकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीन हीन वारि हीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषं विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्य लास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी विनोद मोद मोदितादयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखंड गंड दंड मुंड मंडली विमंडिता प्रचंड चंड रश्मि रश्मि राशि शोभिता शिवा अमंद नंदी नंदिनी धराधरेन्द्र नंदिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी तदंध कांत कांतका प्रियेश कांत कांतका मुरारी कामचारी काम मारी धारिणी शिवा अशेष वेश शून्य देश भरत्रिकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीन हीन वारि हीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषं विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्य लास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी विनोद मोद मोदितादयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखंड गंड दंड मुंड मंडली विमंडिता प्रचंड चंड रश्मि रश्मि राशि शोभिता शिवा अमंद नंदी नंदिनी धराधरेन्द्र नंदिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी। तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा। अशेष वेश शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता। जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा। अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम्। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणि। निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदिता दयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा। अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा। अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि। तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा। अशेष वेश शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता। जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा। अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम्। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणि। निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदिता दयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा। अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा। अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि। तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा। अशेष वेश शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता। जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा। अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम्। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैरपास्य दास्यमेव मास्य हास्यलास्यकारिणि। निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदिता दयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा। अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा। अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि। तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा। अशेष वेश शून्य देश भर्तृकेश शोभिता। गणेश देवतेश शेष निर्निवेश वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा ससंभ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम् विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्य लास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी विनोद मोद मोदिता दयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा अशेष वेष शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा ससंभ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम् विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्य लास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी विनोद मोद मोदिता दयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा अशेष वेष शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निवेश वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा ससंभ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषम् विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्य लास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी विनोद मोद मोदिता दयो दयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणी सदार्य कार्यकारिणी तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा अशेष वेष शून्य देश भर्तृकेश शोभिता। गणेश देवतेश शेष निर्निमेष वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषं। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्यलास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदितादयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा। अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा। अशेष वेश शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निमेष वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषं। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्यलास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदितादयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा। अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा। अशेष वेश शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निमेष वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषं। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्यलास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदितादयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा। अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा। अशेष वेश शून्य देश भर्तृकेश शोभिता। गणेश देवतेश शेष निर्निमेष वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषं। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्यलास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदितादयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा। अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा। अशेष वेष शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निमेष वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषं। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्यलास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी। विनोद मोद मोदितादयोदयो ज्वलान्तका निशुम्भ शुम्भ दम्भ दारणे सुदारुणारुणा अखण्ड गण्ड दण्ड मुण्ड मण्डली विमण्डिता प्रचण्ड चण्ड रश्मि रश्मि राशि शोभिता शिवा। अमन्द नन्दी नन्दिनी धराधरेन्द्र नन्दिनी प्रतीर्ण शीर्ण तारिणि सदार्य कार्यकारिणि तदन्धकान्त कान्तका प्रियेश कान्त कान्तका मुरारि कामचारि काम मारि धारिणी शिवा। अशेष वेष शून्य देश भर्तृकेश शोभिता गणेश देवतेश शेष निर्निमेष वीक्षिता जितस्वसिञ्चितालिकुञ्ज मुञ्च मञ्जुगुञ्जिता समस्तमस्तकस्थिता निरस्तकामकस्तवा। ससम्भ्रमं भ्रमं भ्रमं भ्रमन्ति मूढमानवा मुधा बुधा सुधां विहाय धावमान मानसा अधीन दीनहीन वारिहीन मीन जीवना ददातु सम्प्रदानिशं वशं वदार्थमाशिषं। विलोललोचनाञ्चितोचितैश्चिता सदा गुणैर् अपास्य दास्यमेव मास्य हास्यलास्यकारिणि निराश्रयाश्रयाश्रयेश्वरे सदा वरीयसि करोतु शं शिवानिशं हि शङ्कराङ्कशोभिनी।